श्रुत्वा श्रुत्वा धर्मा धर्मा अशेषेण अशेषेण श्रुत्वा धर्मा अशेषेण पावनानि च पावनानि च पावनानि च सर्वशः सर्वशः श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिर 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 शान्तनवं शान्तनवं युधिष्ठिर शान्तनवं पुनरे पुनरे वाप्य वाप्य भाषद भाषद पुनरे वाप्य भाषद पुनरे वाप्य भाषद युधिष्ठिर शान्तनवं पुनरे वाप्य भाषद श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिर शान्तनवं पुनरे वाप्य भाषद श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिर शान्तनवं पुनरे वाप्य भाषद युधिष्ठिर युधिष्ठिर उवाच उवाच युधिष्ठिर उवाच युधिष्ठिर उवाच